श्रीशिवोवाच देवदेव महादेव भक्तानुग्रहकारक पूर्वं मे कथितानाथ मन्त्राणां सप्तकोटयः इदानीं श्रोतुमिच्छामि कवचं सर्वकामदं महागणपतिर्देवो महासिद्धिप्रदायकः कवचं तस्य देवस्य कृपया वद मे प्रभो। श्रीशिव उवाच लक्षवारसहस्राणि वारितासि मया प्रिये स्त्रीस्वभावान् महादेवी पुनस्त्वं परिपृच्छसि महागोप्यतमं गुह्यं वाञ्छासिद्धिप्रदायकं गुटिका पादुका सिद्धिः तथा केचर सिद्धयः मनोरथमयी सिद्धिः तथा काम्यमयी परा जले जलमयत्वं च वह्नौ वह्निमयं तथा वायौ वायुमयत्वं च भवत्येव न संशयः। ॐ अस्य श्री महागणपति मंत्र विग्रह कवचस्य श्री शिव ऋषिः देवी गायत्री छन्दः श्री महागणपतिर्देवता। ॐ श्रीं ह्रीं क्लीं ग्लौं गं बीजानि गणपतये वरवरदेति शक्तिः सर्वजनं मे वशमानय स्वाहा कीलकम् श्री महागणपति प्रसाद सिद्धये जपे विनियोगः। ॐ श्रीं ह्रीं क्लीं अंगुष्ठाभ्यां नमः ग्लौं गं गणपतये तर्जनीभ्यां नमः वरवरद मध्यमाभ्यां नमः सर्वजनं मे अनामिकाभ्यां नमः वशमानय कनिष्ठिकाभ्यां नमः स्वाहा करतलकर पृष्ठाभ्यां नमः। ॐ श्रीं ह्रीं क्लीं हृदयाय नमः ग्लौं गं गणपतये शिरसे स्वाहा वरवरद शिखायै वषट् सर्वजनं मे कवचाय हुं वशमानय नेत्रत्रयाय वौषट् स्वाहा अस्त्राय फट् भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम्। बीजापूरगदेक्षुकार्मुकरुज चक्राब्जपाशोत्पल व्रीह्यग्रस्वविषाण रत्नकलश प्रोद्यत्कराम्भोरुहः ध्येयो वल्लभय सपद्मकरया सृष्टोज्ज्वलद्भूषया विश्वोत्पत्ति विपत्ति संस्थितिकरो विघ्नेश इष्टार्थदः लं पृथिवी तत्त्वात्मने गन्धं परिकल्पयामि हम आकाशतत्त्वात्मने पुष्पं परिकल्पयामि यं वायुतत्त्वात्मने धूपं परिकल्पयामि रं तेजस्तत्त्वात्मने दीपं परिकल्पयामि वं अमृततत्त्वात्मने अमृतनैवेद्यं परिकल्पयामि सं सर्वतत्त्वात्मने सर्वोपचारान् परिकल्पयामि। ओंकारो मे शिरः पातु श्रींकारः पातु भालकम् ह्रीं बीजं मे ललाटे व्यात् क्लीं बीजं भ्रूयुगं मम ग्लौं बीजं नेत्रयोः पातु गं बीजं पातु नासिकां गं बीजं मुखपद्मे व्यात् महासिद्धि फलप्रदम् नकारो दन्तयोः पातु पकारो लम्बिकां मम तकारः पातु मे ताल्लोः यकार ओष्ठयोर्मम वकारः कण्ठदेशे व्यात् रकारश्चोपकण्ठके द्वितीयं तु वकारो मे हृदयं पातु सर्वदा रकारस्तु द्वितीयो वै उभौ पार्श्वौ सदा मम डकार उदरे पातु सकारो नाभिमण्डले
वकारः पातु मे लिङ्गं जकारः पातु गुह्यके नकारः पातु मे जङ्घे मेकारो जानुनोर्द्वयोः वकारः पातु मे गुल्फौ झकारः पादयोर्द्वयोः माकारस्तु सदा पातु दक्षपादाङ्गुलीषु च नकारस्तु सदा पातु वामपादाङ्गुलीषु च यकारो मे सदा पातु दक्षपादतले तथा स्वाकारो ब्रह्मरूपाख्यो वामपादतले तथा हाकारः सर्वदा पातु सर्वाङ्गे गणपः प्रभुः पूर्वे मां पातु श्रीरुद्रो श्रीं ह्रीं क्लीं फट् कलाधरः आग्नेयां मे सदा पातु ह्रीं श्रीं क्लीं लोकमोघनः दक्षिणे श्रीमयः पातु क्रीं ह्रं ऐं ह्रीं ह स्रौं नमः नैऋत्ये निरुतिः पातु आं ह्रीं क्रों क्रों नमो नमः पश्चिमे वरुणः पातु श्रीं ह्रीं क्लीं फट् हस्रौं नमः वायुर्मे पातु वायव्ये ह्रूं ह्रीं श्रीं स्प्रें नमो नमः उत्तरे धनदः पातु श्रीं ह्रीं श्रीं ह्रीं धनेश्वरः ईशान्ये पातु मां देवो ह्रौं ह्रीं जूं सः सदाशिवः प्रपन्नपारिजाताय स्वाहा मां पातु ईश्वरः ऊर्ध्वं मे सर्वदा पातु गं ग्लां ग्लौं क्लीं हस्रौं नमः अनन्ताय नमः स्वाहा अधस्ताद्दिशि रक्षतु पूर्वं मां गणपः पातु दक्षिणे क्षेत्रपालकः पश्चिमे पातु मे दुर्गा ऐं ह्रीं क्लीं चण्डिका शिवा उत्तरे वटुकः पातु ह्रीं वं वं वटुकः शिवः स्वाहा सर्वार्थसिद्धेश्च दायको विश्वनायकः पुनः पूर्वे च मां पातु श्रीमानसितभैरवः आग्नेयां पातु नो ह्रीं ह्रीं ह्रुं क्रों क्रों रुरुभैरवः दक्षिणे पातु मे क्रौं क्रों ह्रैं ह्रैं मे चण्डभैरवः नैऋत्ये पातु मे ह्रीं ह्रूं ह्रौं ह्रौं ह्रीं ह्रीं हस्रैं नमः स्वाहा मे सर्वभूतात्मा पातु मां क्रोधभैरवः पश्चिमे ईश्वरः पातु क्रीं क्लीं उन्मत्तभैरवः वायव्ये पातु मे ह्रीं क्लीं कपाली कमलेक्षणः उत्तरे पातु मे देवो ह्रीं ह्रीं भीषणभैरवः ईशान्ये पातु मां देवो क्लीं ह्रीं संहारभैरवः ऊर्ध्वं मे पातु देवेशः श्रीसम्मोहनभैरवः अधस्तात् वटुकः पातु सर्वतः कालभैरवः इतीदं कवचं दिव्यं ब्रह्मविद्याकलेवरं गोपनीयं प्रयत्नेन यदि चेदात्मनः सुखं जननी जारवद्गोप्य विद्यैष्येत्यागमाजगुः अष्टम्याञ्च चतुर्दश्यां सङ्क्रान्तो ग्रहणेष्वपि भौमे वश्यं पठेद्धीरो मोहयत्यखिलं जगत् एकावृत्त्या भवेद्विद्या द्विरावृत्त्या धनं लभेत् त्रिरावृत्त्या राजवश्यं तुर्यावृत्त्याखिलाः प्रजाः पञ्चावृत्त्या ग्रामवश्यं षडावृत्त्या च मन्त्रिणः सप्तावृत्त्या सभावस्या अष्टावृत्त्या भुवश्रियं नवावृत्त्या च नारीणां सर्वाकर्षणकारकं दशावृत्तिः पठे नित्यं षण्मासाभ्यासयोगतः देवता वशमायाति किं पुनर्मानवा भुवि कवचस्य च दिव्यस्य सहस्रावर्तनान्नरः देवता दर्शनं सद्यो नात्र कार्या विचारणा अर्धरात्रे समुत्थाय
चतुर्थ्यां भृगुवासरे रक्तमाल्यांबरधरो रक्तगन्धानुलेपनः सावधानेन मनसा पठेदेकोत्तरं शतं स्वप्ने मूर्तिमयं देवं पश्यत्येव न संशयः इदं कवचमज्ञात्वा गणेशं भजते नरः कोटिलक्षं जपित्वापि न मन्त्रसिद्धिदो भवेत् पुष्पाञ्जल्यष्टकं दत्त्वा मूलेनैव सकृत् पठेत् अपि वर्षसहस्राणां पूजायाः फलमाप्नुयात् भूर्जे लिखित्वा स्वर्णस्तां गुटिकां धारयेद्यदि कण्ठे वा दक्षिणे बाहौ सकुर्याद्दासवज्जगत् न देयं परशिष्येभ्यो देयं शिष्येभ्य एव च अभक्तेभ्योऽपि पुत्रेभ्यो दत्त्वा नरकमाप्नुयात् गणेशभक्तियुक्ताय साधवे च प्रयत्नतः दातव्यं तेन विघ्नेशः सुप्रसन्नो भविष्यति सुप्रसन्नो भविष्यति सुप्रसन्नो भविष्यति सुप्रसन्नो भविष्यति विघ्नेशः सुप्रसन्नो भविष्यति विघ्नेशः सुप्रसन्नो भविष्यति। इति श्रीदेवी रहस्ये श्रीमहागणपति मंत्र विग्रह कवचं संपूर्णम् विग्रह कवचं संपूर्णम्। ओम महागणपतये नमः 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 ओम महागणपतये नमः।